श्रीगणपति अथर्वशीर्षोपनिषत् ओ भद्रम् कर्णेभिः शृणु या मदेवाः भद्रम् पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैले स्तुष्टु वागुंसस्तनोभिः यशेमदेवहितम् यदायुः स्वस्ति न इन्द्रो स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अनिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम् शान्ति शान्तिः ॐ नम् नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतम् वच्मि सत्यम् वच्मि अव त्वम् माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानामशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोध्वातात् अवाधरातात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् त्वत्तोजायते सर्वम् जगदिदम् त्वत्तस्तिष्ठति सर्वम् जगदिदम् त्वयि लयमेष्यति सर्वम् जगदिदम् त्वयि प्रत्येति त्वम् भूमिरापो नलो निलो नभः त्वम् चत्वारि वापरिमिता पदानि त्वम् गुणत्रयादीतः त्वम् कालत्रयादीतः त्वम् देहत्रयातीतः त्वम् मूलाधारश्चितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाम् योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमा त्वम् ब्रह्म भोर्भुवः सुभरो गणादीम् पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्तुलसितम् तारेण रुद्धम् एतत्तवमनिस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् साङ्ख्या सन्धिः सैषा गणेशविद्या गणहर्षिः विचित् गायत्री छन्दः गणपतिर्देवता ओम् गङ्गणपतये नमः विद्महे विद्महेन्दाय धीमहि तन्नो दन्दिः प्रचोदयात् एकदन्तम् चतुर्हस्तम् पाशमङ्गुशदारिणम् रदं च वरदं हस्तैर्भिभ्राणम् रक्तं लम्बोदरं शोर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्बिनम् देवं जगत्कारणमच्युतम् आविर्भोदञ्च सृष्ट्यादौ प्रकृतेः पुरुषात् एवम् ध्यायति यो नित्यम् स योगी योगिनाम्बरः ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये अस्तु लम्बोदराय एकचन्दाय विघ्नविनाशिने शिवसुधाय शरदमूर्तये नमो नमः एतदसर्वशीलशं व्योधीते स ब्रह्म भूयाय कल्पते स सर्व बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतम् पापम् नाशयति प्रातरधीयानो रात्रिकृतम् पापम् नाशयति सायम् प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो वैघ्नो भवति धर्मार्थ काममोक्षम् च विन्दति इदमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यम् यम् काममधीते तम् तमणेन साधयेत् अनेन, साधयेत अनेन गणपतिमभिषिञ्चति शपाग्नी भवति चतुर्थ्या मनस्मम् जपति स विद्यावान् भवति इति सर्वनवाक्यम् ब्रह्माद्यावरणम् विद्यात् न बिभेति कदाच नेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति सर्वाञ्चितफलमवाप्नोति यः साध्य समिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्याम् प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति एवम् वेद इत्युपनिषत् ॐ भद्रम् कर्णेऽभिः शृणुयाम देवा भद्रम् पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैः स्तुष्टुवाकुञ्चस्तनूभिः यशे मदेवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्तिशान्तिः शान्ति